ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः अथ सप्तमोऽध्यायः। श्रीशुक उवाच एवं ब्रुवाणं मैत्रेयं द्वैपायनसुतो बुधः प्रीणयन्निव भारत्य विदुरप्रत्यभाषत। विदुर उवाच ब्रह्मन् कथं भगवद चिन्मात्रस्याविकारिणः लीलया चाभियुज्येरन् निर्गुणस्य गुणाक्रियाः। क्रीडायामुद्यमोर्भस्य कामश्चिक्रीडिशान्यतः स्वतस्तृप्तस्य च कथं निवृत्तस्य सदान्यतः। अस्राक्षीत् भगवान् विश्वं गुणमय्यात्ममायया तया संस्थापयत्येतद् भूय प्रत्यभिधास्यति। देशदः कालदो योऽसा ववः तस्वतोऽन्यतः अविलुप्तावबोधात्मा सायुज्येता जया कथं। भगवानेक एवैष सर्वक्षेत्रष्वस्थितः अमुष्य दुर्भगत्वं वा केशो वा कर्मभिः कुतः। एतस्मिन् मे मनो विद्वन् खिद्यते ज्ञानसङ्गडे तन्न पराणुद विभो कश्मलं मानसं महत्। श्रीशुक उवाच स इत्थं चोदितक्षत्रा तत्त्वजिज्ञासुना मुनिः प्रत्याह भगवच्चित्त स्मन्यन्निव गदस्मयः। मैत्रेय उवाच सेयं भगवदो माया यन्न येन विरुध्यते ईश्वरस्य विमुक्तस्य कार्पण्यमुदबन्धनं यदर्थेन विनामुष्य पुंस आत्मविपर्ययः प्रीतयद उपद्रष्टुर्स्वशिरच्छेदनादिकः यथा जले चन्द्रमसः कबादिस्तत्कृतो गुणः दृश्यते सन्नभिद्रष्टुर् आत्मनो नात्मनो गुणः स वै निवृत्तिधर्मेण वासुदेवानुकम्पया भगवद्भक्तियोगेन तिरोधत्ते शनैरिह यदेन्द्रियोपरामोध द्रष्टात्मनि परे हरौ विलीयन्ते तदा क्लेशा संसुप्तस्येव कृत्स्नशः अशेषः संक्लेशशमं विदत्ते गुणानुवादश्रवणं मुरारे कुतः पुनश्चरणारविन्द परागः सेवारतिरात्मलब्धा। विदुर उवाच संच्छिन्न संशयको मह्यं तव सूक्तासिना विभो उभयत्रापि भगवन् मनो मे सम्प्रधावति स्वाध्वेदध्याहृदं विद्वन् आत्ममायायनं हरेः आभाद्यपार्थं निर्मूलं विश्वमूलं न्ययद्बहिः यश्च मूढतमो लोके यश्च बुद्धे परं गतः तावुभौ सुखमेधेते क्लिश्यत्यन्तरितो जनः अर्थाभावं विनिश्चित्य प्रतीतस्याभिनात्मनः तां चाभियुष्मचरणसेवः याहं पराणुदे यस्तेवया भगवतः कुडस्तस्य मधुष्विदः रतिरासो भवेतीव्रः पादयोर्व्यसनार्दनः दुरापाह्यल्पतसाखे सेवा वैकुण्ठवत्मसु यत्रोपगीयते नित्यं देवदेवो जनार्दनः सृष्ट्वाग्रे महदादीनि सविकाराण्यनुक्रमात् तेभ्यो विराजमुद्धृत्य तमनुप्राविशद्विभुः यमाहुर्याद्यं पुरुषं सहस्राख्यूरुबाहुकं यत्र विश्व इमे लोका सविकासं समासते यस्मिन् दशविध प्राणः सेन्द्रियार्थे स्त्रियस्त्रिवृत् त्वयेरिदो यदो वर्णा तद्विभूतिर्वदस्वनः यत्र पुत्रैश्च पौत्रैश्च नप्तभिः सह गोत्रशैः प्रजा विचित्रा कृतय आसन्याभिरिदं ततं प्रजापतीनां सपदिश्च प्लेकान् प्रजापतिन् सर्गांश्चैवानुसर्गांश्च मनून्मन्वन्तराधिपान् एतेषामभिवंशाश्च वंशानुचरितानि च उपर्यद्धश्च ये लोका भूमेर्मित्रात्मजासते तेषां संस्थां प्रमाणं च
भूर्लोकस्य च वर्णय तिर्यङ्मानुषदेवानां सरीसृपपतत्रिणां वेदनः सङ्गमं संव्यूहं गार्भस्वेदद्विजोद्भिदां गुणावत्तदारै विश्वस्य सर्गस्तिप्यपयाश्रयं सृजद श्रीनिवासस्य व्याचक्ष्वोदारविक्रमं वर्णाश्रमविभागाश्च रूपशीलस्वभावतः ऋषीणां जन्म कर्मादि वेदस्य च विकर्षणं यज्ञस्य च विधानानि योगस्य च पदप्रभो नैष्कर्म्यस्य च सांख्यस्य तन्त्रं वा भगवत् स्मृतं पाखण्डपदवैषम्यं प्रतिलोमनिवेशनं जीवस्य गदयो याश्च यावतीर्गुणकर्मजाः धर्मार्थकाममोक्षाणां निमित्तान्यविरोधतः वार्ताया दण्डनीतेश्च श्रुतस्य च विधिं पृथक् श्राद्धस्य च विधिं ब्रह्मन् पितॄणां सर्गमेव च ग्रहनक्षत्रताराणां कालावयवसंस्थितिं दानस्य तपसो वापि यच्चेष्टापूर्तयो फलं प्रवासस्तस्य यो धर्मो यश्च पुंस उतापति येन वा भगवतं श्रेष्य धर्मयो निर्जनार्दनः सम्प्रदिशति वा येषाम् एतदाख्याहि चानक अनुव्रतानां शिष्याणां पुत्राणां च द्विजोत्तमम् अनापृष्टमपि ब्रूयुर्गुरवो दीनवत्सलाः तत्त्वानां भगवंस्तेषां कथिता प्रतिसक्रमः तेऽत्र मां चे उपासीरन् क ऊस्वीदनुशेखरते पुरुषस्य च संस्थानं स्वरूपं वा परस्य च ज्ञानं च नैगमं यत्तद् गुरुशिष्यप्रयोजनं निमित्तानि च तस्येह प्रोक्तान्यज्ञकसूरुभिः स्वदो ज्ञानं कुतः पुंसां भक्तिर्वैराग्यमेव वा एतान् मे पृच्छद प्रश्नान् हरे कर्म विवित्सया ब्रूहि मे ज्ञस्य मित्रात्यात् दैजया नष्टचक्षुषः सर्वे वेदाश्च यज्ञाश्च तपोदानानि चानक जीवाभयप्रदानस्य न कुर्वीरन् कलामपि श्रीशुक उवाच स इदमापृष्टपुराणकल्पः कुरु प्रधानेन मुनिप्रधानः प्रवृद्धहर्षो भगवत्कथायां संचोदितस्तं प्रहसन्निवाह इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे सप्तमोऽध्यायः सर्वज्ञगोविन्द नाम संकीर्तनं गोविन्दा गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।